राष्ट्रपति पदासीना द्रौपदी मुर्मु अस्ति सूरीनाम यात्रायां चंद्रिका प्रसाद संतोखी इत्येतेन कृतं राजकीय सम्मान पुरस्सरं स्वागतम्। सूरीनाम देशे भारतीयानाम् आगमनस्य 50-अधिकैकशतवर्षाणां परिपूर्तेः विशिष्टोत्सवे भविष्यति मुख्यातिथिः। विश्व पर्यावरण दिवसे अद्य नवदिल्ल्याम् आयोज्यमानस्य विश्व पर्यावरण दिवसीय समारोहस्य अवसरे प्रधानमंत्री नरेंद्र मोदी करिष्यति संबोधनम्। बालासोरे रेल दुर्घटनायाः अनन्तरं समुद्धार कार्यं तीव्रतरम्। दुर्घटनास्थलतः रेल परिचालनाय रेखाद्वये एव रेलयानानाम् आगमनं प्रत्यागमनमपि समारब्धम्। रेलमन्त्री बुधवासरस्य प्रातः यावत् सामान्यस्थितिभ्यः आशां प्रकटितवान्। भारत संयुक्त राज्यामेरिका देशयोः रक्षामन्त्रिणोः मिथः अद्य दिल्ल्यां भविष्यति द्विपक्षीया वार्ता। रक्षा नवाचाराणि औद्योगिक सहयोगं च समेत्य अन्यपक्षेषु भविष्यति चर्चा। शिलातैलादीनाम् अपचीयमानमूल्येषु नियन्त्रणाय उत्पादने नैयून्यं करिष्यति सऊदी अरब इत्येषः। जुलाई मासतः प्रतिदिनं 10 लाख बैरल परिमितं शिलातैलं न्यूनं करिष्यति। जर्मनी देशस्य सुहल नगरे आयोज्यमाने कनिष्ठलक्ष्य वेध विश्वचषक प्रतियोगितायां भारतीय युव क्रीडकानाम् अद्भुतं प्रदर्शनं जायमानमस्ति। रविवासरे भारतम् 1 स्वर्णं, 1 रजतं, 1 कांस्य पदकं च विजितवत्। नोवाक जोकोविच इत्येषः 17वारं फ्रेंच ओपन इत्यस्य उपान्त्यचक्रे प्रविष्टः। राफेल नडाल इत्यस्य कीर्तिस्तंभः ते ध्वस्तः। कार्लोस अल्कराज इत्येतेन अपि उपान्त्यचक्रे प्रवेशः प्राप्तः। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। राष्ट्रपति पदासीना द्रौपदी मुर्मु सूरीनाम सर्बिया देशयोः आधिकारिक यात्रायाम् अस्ति। द्रौपदी मुर्मु सूरीनाम राष्ट्रपतेः चंद्रिका प्रसाद संतोखी इत्यस्य निमन्त्रणम् अवाप्य तदीयं सूरीनाम देशं गतवती। सूरीनामस्य राष्ट्रपतिना चंद्रिका प्रसाद संतोखी इत्येतेन राजकीय सम्मान पुरस्सरं तस्याः स्वागतं कृतम्। तावत् द्रौपदी मुर्मु वर्या जून मासस्य 6 दिनाङ्कं यावत् सूरीनाम देशे भविष्यति। सूरीनाम देशे भारतीयानाम् आगमनस्य 50-अधिकैकशतवर्षाणां परिपूर्तेः विशिष्टे उत्सवे राष्ट्रपतिः मुख्यातिथिः भविष्यति। द्रौपदी मुर्मु वर्यायाः एतस्याः यात्रायाः केन्द्रं द्वयोः देशयोः वाणिज्यिक समुदायस्य कृते वाणिज्यावकाशानां सम्भावनानाम् अन्वेषणार्थं प्रोत्साहनमस्ति। अद्य जून मासस्य 5 दिनाङ्कः अस्ति। अद्य विश्व पर्यावरण दिवसः आचर्यते। नवदिल्लीस्थे विज्ञानभवने आयोज्यमानस्य विश्व पर्यावरण दिवसीय समारोहस्य अवसरे प्रधानमंत्री नरेंद्र मोदी मुख्य अतिथिः भविष्यति। एतस्मिन् कार्यक्रमे केन्द्रीय पर्यावरण वन जलवायु परिवर्तन मंत्री किंवा श्रमाजीविका मंत्री भूपेन्द्र यादवः, अथ केन्द्रीय पर्यावरण वन जलवायु परिवर्तन राज्यमंत्री किंवा उपभोक्तृ प्रकरण खाद्य सार्वजनिक वितरण राज्यमंत्री अश्विनी कुमार चौबे च उपस्थितौ भविष्यतः। अवधातव्यमस्ति यत् विश्व पर्यावरण दिवसः प्रतिवर्षं जून मासस्य 5 दिनाङ्के आचर्यते। एतस्य दिवसस्य आचरणपरम् उद्देश्यं जनेषु पर्यावरण विषये जागरूकता प्रवर्धनार्थम् अस्ति इति सर्वविदितमेव। बालासोर रेल दुर्घटनायाः अनन्तरं तीव्रतरं समुद्धारकार्याणां सम्पादनात् पश्चात् भारतीय रेल परिचालनं सम्बद्धस्य रेलमार्गस्य पुनः आरम्भार्थम् अजस्रप्रयत्नान् कृतवत्। अथ 51 होराणाम् अनन्तरम् एतस्मिन् कर्मणि साफल्यं च अवाप्तमस्ति। अत एव ह्यः सायं दुर्घटनास्थलतः रेल परिचालनाय रेखाद्वये एव रेलयानानाम् आगमनं प्रत्यागमनम् अपि समारब्धम्। रेलमन्त्री उक्तवान् यत् विभागसम्बद्धाः सर्वे अपि अधिकारिणः रेलयानानां परिचालनाय सुगमतार्थम् अहर्निशं कार्यं कुर्वन्तः सन्ति। चुकी है
टोटल रात में करीब करीब 7 गाड़ियां प्लान्ड है और एकदम नॉर्मलाइजेशन की तरफ ले जाना है। और बहुत ही संवेदना के साथ जिन परिवारों के मेंबर्स खो गए उनको किसी न किसी जल्दी से जल्दी उनके पास उनके परिवारजन पहुंचे, ये हमारा दायित्व अभी खत्म नहीं हुआ है। रेलमंत्री अश्विनी वैष्णवः दुर्घटनास्थले रेलपथगतानुरक्षणाधिकारिणां निरन्तरं निरीक्षमाणः अस्ति, परन्तु दुर्घटना एषा यतः बृहती अतः रेलयानानां पूर्णतः सम्यक् सञ्चालनाय कथञ्चित् अधिकसमयः भवितुं शक्नोति। रेलमंत्री तावत् दुर्घटनाविषये स्ववक्तव्यक्रमे भावविह्वलः अपि दृष्टिङ्गतः। केंद्रीय रेलमंत्री अश्विनी वैष्णवः ओडिशा राज्यस्य बालासोर क्षेत्रीये रेल दुर्घटनास्थले क्षेत्रकर्मचारिणां कार्याणि निरीक्षितवान्, तान् सम्मिल्य च सर्वान् प्रोत्साहितवान् अपि। इतः पूर्वम् अश्विनी वैष्णवः रेल विभागपक्षतः दुर्घटनाविषये केन्द्रीयान्वेषणाभिकरणाय घटनाक्रमकारणानि अन्वीक्षितुम् अनुशंसितवान् अस्ति। स्वास्थ्य मंत्री डॉक्टर मनसुख मांडविया भुवनेश्वरस्थे अखिल भारतीय आयुर्विज्ञान संस्थाने बालासोर रेल दुर्घटनायां व्रणितानां चिकित्सा विषये समीक्षोपवेशनम् अनुष्ठितवान्। स्वास्थ्य मंत्री तत्रत्य वरिष्ठ चिकित्सकैः अधिकारिभिश्च समं विहिते उपवेशने विभिन्नेषु चिकित्सालयेषु उपचारार्थं प्रवेशितानां व्रणितानां विवरणं ज्ञातवान्। अथ च गभीररूपेण व्रणितेभ्यः दिल्लीतः चिकित्सकानां विशिष्टदलम् आहूतवान् अस्ति। कई लोगों को क्रिटिकल केयर की भी आवश्यकता है, उसको बेस्ट ट्रीटमेंट मिल पाए इसलिए दिल्ली एम्स के नेतृत्व में लेडी हार्डिंग्स हॉस्पिटल, आरएमएल हॉस्पिटल सभी के एक्सपर्ट डॉक्टर को लेके एयरफोर्स के स्पेशल प्लेन के द्वारा एक टीम भुवनेश्वर आ पहुंची है। इस टीम के साथ कई मॉडर्न इक्विपमेंट भी है ताकि ट्रीटमेंट और ऑपरेशन में उसका उपयोग किया जा सके। बालासोर क्षेत्रे रेलयान दुर्घटनायाः पश्चात् तीव्रतरं समुद्धारकार्याणि जायमानानि सन्ति। राष्ट्रियापत्प्रतीकारबलस्य अनेकदलैः तत्र समुद्धारकार्याणि तीव्रतराणि निष्पाद्यन्ते। राष्ट्रियापत्प्रतीकारबलस्य महानिदेशकः अतुल करवालः संसूचितवान् यत् आपदुद्धारकार्याणि प्रायः पूर्णानि जातानि सन्ति। तेन साहाय्योद्धारकर्मणि स्थानीयनागरिकेभ्यः प्राप्यमाणः सहयोगः विशेषतः प्रशंसितः। Rescue operation is more or less complete. I don't think there is any other possibility of locating a live or a dead victim in this wreckage, and it's been checked a few times. So rescue operation is more or less complete. Now I think the train traffic will become normal, and hopefully we'll have a lot of people getting well very soon who got injured. So the loss of life will not go up. That's my hope. NDRF is the lead federal force, so we are a force who bring the latest know-how, the latest technology, the latest SOPs to the situation, and we dynamically review what we are doing and why we are doing it, how can we improve. So now also I had an interaction with my boys to find out over the last 36 hours, 48 hours, what have we learned from this situation that we can now look at and improve our functionings. केन्द्रीय गृहमंत्री अमित शाहः इम्फाल दीमापुर राष्ट्रीय राजमार्गद्वये समग्र पिधानं दूरीकर्तुं मणिपुरस्य जनान् आहूतवान् अस्ति। सः एकस्मिन् ट्वीट माध्यमेन राज्यस्य जनेभ्यः अन्यौषधेः अन्य आवश्यकाद् वस्तूनाम् अबाधितप्रवेशः महत्वपूर्णः इति अध्यर्थितवान्। स्थितिविषये चिन्तां प्रकटयन् अमित शाहः नागरिकसमाजसङ्घटनानां कृते आह्वानं कृतवान् यत् ते सर्वेषां हितधारकाणां मध्ये सहमतिनिर्माणे भूमिकां निर्वहन्तु इति। रक्षामंत्री राजनाथ सिंह भारतम् आगम्यमानेभ्यः संयुक्तराज्यामेरिकीय रक्षा सचिवेन लॉयड ऑस्टिन इत्येतेन सह द्विपक्षीय वार्तालापं कर्तुं सन्नद्धः। एतस्मिन् सत्रे औद्योगिक सहकार्यसहिताः अनेके द्विपक्षीय रक्षा सहयोगेन विषयेषु सम्बद्धाः
चर्चाः भवितुम् अर्हन्ति। संयुक्तराज्यामेरिकीयः रक्षामन्त्री लॉयड ऑस्टिन इत्येषः ह्यः एव सिङ्गापुरतः भारतम् आगतः। भारत संयुक्तराज्यामेरिका देशयोः रक्षासहयोगम् अधिकं दृढं कर्तुं तस्य यात्रा महत्त्वपूर्णा इति मन्यते। लॉयड ऑस्टिन इत्येषः अन्यान् नेतॄन् समेत्य रक्षामन्त्री राजनाथसिंहं सम्मेलिष्यति। लॉयड ऑस्टिन इत्यस्य भारतयात्रा अतीव महत्त्वपूर्णा मन्यते, यतः प्रधानमन्त्री नरेन्द्र मोदी एतस्य मासस्य एव अन्ते संयुक्तराज्यामेरिकादेशं गमिष्यति। तावत् संयुक्तराज्यामेरिकीय रक्षामन्त्रिणा लॉयड इत्यनेन भारतयात्रायाः विषये ट्वीट कृत्वा उक्तं यत् रक्षाक्षेत्रीयं सहयोगं सुदृढं कर्तुं प्रमुखनेतृवृन्दं सम्मिलितुम् अहं भारतं प्रति आगच्छामि इति। वयं मिलित्वा स्वतन्त्रस्य मुक्तस्य च भारतप्रशान्तक्षेत्रस्य विकासार्थं सहभावेन अनुसरामः। शिलातैलादीनाम् अपचीयमानमूल्येषु नियन्त्रणाय उत्पादने नैयून्यं करिष्यति सऊदी अरब इत्येषः। जुलाई मासतः प्रतिदिनं 10 लाख बैरल परिमितं शिलातैलं न्यूनं करिष्यति। मध्य यूरोपीय देशानां विश्वविद्यालयीय छात्राणां 13 वार्षिकं प्राच्यविद्यासम्मेलनं क्रोएशिया देशस्य राजधान्यां ज़ाग्रेब इत्यत्र आयोजितम्। सम्मेलनस्य उद्घाटनसत्रे अतिथिवक्ता डॉक्टर चंद्रभूषण झाः पूर्वाग्रहं विना तर्कसहितं यथायोग्यं च विषयाणाम् उपस्थापनार्थं प्रतिभागिनः प्रबोधितवान्। तत्र पोलैंड, क्रोएशिया, स्लोवेनिया, ऑस्ट्रिया प्रभृति विश्वविद्यालयानां छात्राः, शोधार्थिनः, प्राध्यापकाः, विद्वांसः च सहभागं कृतवन्तः। सम्मेलनस्य विविधसत्रेषु यूरोपस्य प्रथमसंस्कृतवैयाकरणविषये, वैदिकज्योतिषे, भारतीयदर्शने, योगादिसम्बद्धेषु विविधविषयेषु शोधपत्राणां प्रस्तुतिः अभवत्। अवधातव्यमस्ति यत् सम्मेलनस्य अग्रिमं संस्करणं पोलैंड देशस्य पोज्नन् विश्वविद्यालये भविष्यति। भारतीय ज्ञानपरम्परायां नाट्यशास्त्रम् इत्येतं विषयम् अवलम्ब्य दिल्ली स्थिते माता सुन्दरी महाविद्यालये अनतिचिरमेव दिवसव्यापिन्याः संगोष्ठ्याः आयोजनं दिल्ली संस्कृताकादम्याः तत्त्वावधाने अभवत्। कार्यक्रमस्य आयोजनं माता सुन्दरी महाविद्यालयेन संस्कृतविभागेन कृतम्। एतस्यां संगोष्ठ्यां मुख्यातिथिरूपेण दिल्ली विश्वविद्यालयस्य संस्कृतविभागाध्यक्षः प्रोफेसर ओमनाथ विमली, प्रमुखवक्तृरूपेण संस्कृतविभागस्य एव वरिष्ठा आचार्या प्रोफेसर मीरा द्विवेदी, अध्यक्षारूपेण च माता सुन्दरी महाविद्यालयस्य प्राचार्या प्रोफेसर हरप्रीत कौरः सहभागिताम् अकुर्वन्। एतस्मिन् अवसरे महाविद्यालयस्य संस्कृतविभागाध्यक्षं डॉक्टर कुलदीप सहगल इत्येतं समेत्य अन्ये विभागीयाः प्राध्यापकाः, छात्राः, अतिथयः च उपस्थिताः आसन्। जर्मनी देशस्य सुहल नगरे आयोज्यमाने कनिष्ठ लक्ष्यवेध विश्वचषक प्रतियोगितायां भारतीय युवक्रीडकानाम् अद्भुतं प्रदर्शनं जायमानमस्ति। रविवासरे भारतम् 1 स्वर्णं, 1 रजतं, 1 कांस्यपदकं च विजितवत्। भारतीय लक्ष्यवेधकौ गौतभनोट अभिनवशौ च 10 मीटर भुशुण्डी मिश्रित दलस्पर्धायां स्वर्णपदकं प्राप्तुं दृष्टिम् अस्थापयत्। अन्तिमद्वन्द्वे च भारतीययुगलं फ्रांस देशस्य युगलं 17-7 इति अङ्कान्तरालेन पराजितुं समर्थम् अभवत्। नोवाक जोकोविच इत्येषः 17 वारं फ्रेंच ओपन इत्यस्य उपान्त्यचक्रे प्रविष्टः। राफेल नडाल इत्यस्य कीर्तिस्तम्भः ते ध्वस्तः। कार्लोस अल्कराज इत्यनेन अपि उपान्त्यचक्रे प्रवेशः प्राप्तः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।